चतुर्थोपदेशः। नमः शिवाय गुरवे नादबिन्दुकलात्मने निरञ्जनपदं याति नित्यं तत्र परायणः। अथेदानीं प्रवक्ष्यामि समाधिक्रममुत्तमं मृत्युघ्नं च सुखोपायं ब्रह्मानन्दकरं परं। राजयोगः समाधिश्च उन्मनी च मनोन्मनी अमरत्वं लयस्तत्त्वं शून्यशून्यं परं पदम्। अमनस्कं तथा द्वैतं निरालम्बं निरञ्जनं जीवनमुक्तिश्च सहजा तुर्यचेत्येकवाचकः। सलिले सैन्धवं यद्वत् साम्यं भजति योगतः तथात्ममनसोरैक्यं समाधिरभिधीयते। यदा संक्षीयते प्राणो मानसं च प्रलीयते तदा समरसत्वं च समाधिरभिधीयते। तत्समं च द्वयोरैक्यं जीवात्म परमात्मनोः प्रनष्टसर्वसङ्कल्पः समाधिः सोऽभिधीयते। राजयोगस्य माहात्म्यं को वा जानाति तत्त्वतः ज्ञानं मुक्तिः स्थितिः सिद्धिर्गुरुवाक्येन लभ्यते। दुर्लभो विषयत्यागो दुर्लभं तत्त्वदर्शनं दुर्लभा सहजावस्था सद्गुरोः करुणां विना। विविधैरासनैः कुम्भैर्विचित्रैः करणैरपि प्रबुद्धायां महाशक्तौ प्राणः शून्ये प्रलीयते। उत्पन्नशक्तिबोधस्य त्यक्तनिःशेषकर्मणः योगिनः सहजावस्था स्वयमेव प्रजायते। सुषुम्नावाहिनी प्राणे शून्ये विशति मानसे तदा सर्वाणि कर्माणि निर्मूलयति योगवित्। अमराय नमस्तुभ्यं सोऽपि कालस्त्वयाजितः पतितं वदने यस्य जगदेतच्चराचरं। चित्ते समत्वमापन्ने वायौ व्रजति मध्यमे तदा मरोलिवज्रोलि सहजोलि प्रजायते। ज्ञानं कुतो मनसि सम्भवतीह तावत् प्राणोऽपि जीवति मनो म्रियते न यावत्। प्राणो मनोद्वयमिदं विलयं नयेद्यो मोक्षं स गच्छति नरो न कथञ्चिदन्यः। ज्ञात्वा सुषुम्ना सदभेदं कृत्वा वायुं च मध्यगं स्थित्वा सदैव सुस्थाने ब्रह्मरन्ध्रे निरोधयेत्। सूर्यचन्द्रमसौ धत्तः कालं रात्रिन्दिवात्मकं भोक्तृसुषुम्नाकालस्य गुह्यमेतदुदाहृतं। द्वासप्ततिसहस्राणि नाडीद्वाराणि पञ्जरे सुषुम्नाशाम्भवी शक्तिः शेषात्स्त्वेव निरर्थकः। वायुः परिचितो यस्मात् अग्निना सह कुण्डलीं बोधयित्वा सुषुम्नायां प्रविशेद निरोधतः। सुषुम्नावाहिनी प्राणे सिद्ध्यत्येव मनोन्मनी अन्यथा त्वितराभ्यासः प्रयासायैव योगिनां। पवनो बध्यते येन मनस्तेनैव बध्यते मनश्च बध्यते येन पवनस्तेन बध्यते। हेतुद्वयं तु चित्तस्य वासना च समीरणः तयोर्विनष्ट एकस्मिन् तौ द्वावपि विनश्यतः। मनो यत्र विलीयेत पवनस्तत्र लीयते पवनो लीयते यत्र मनस्तत्र विलीयते। दुग्धाम्भुवत्समीलितावुभौ तौ तुल्यक्रियौ मानसमारुतौ हि यत्तो मरुत्तत्र मनः प्रवृत्तिर्यतो मनस्तत्र मरुत्प्रवृत्तिः। तत्रैकनाशादपरस्य नाश एकप्रवृत्तेरपरप्रवृत्तिः अधस्त्वयोश्चेन्द्रियवर्गवृत्तिः प्रध्वस्तयोर्मोक्षपदस्य सिद्धिः। रसस्य मनसश्चैव चञ्चलत्वं स्वभावतः रसो बद्धो मनोबद्धं किं न सिद्ध्यति भूतले। मूर्छितो हरते व्याधिन् मृतो जीवयति स्वयं बद्धः खेचरतां धत्ते रसो वायुश्च पार्वती। मनःस्थैर्यं स्थिरो वायुः ततो बिन्दुः स्थिरो भवेत्। बिन्दुस्थैर्यात् सदा सत्वं पिण्डस्थैर्यं प्रजायते। इन्द्रियाणां मनोनाथो
मानो नाथस्तु मारुतः मारुतस्य लयो नाथः स लयो नादमाश्रितः सोऽयमेवास्तु मोक्षाख्यो मास्तु वापि मतान्तरे मनः प्राणलये कश्चिद् आनन्दः सम्प्रवर्तते प्रनष्टश्वासनिश्वासः प्रध्वस्तविषयग्रह निश्चेष्टो निर्विकारश्च लयो जयति योगिनाम् उच्छिन्न सर्वसङ्कल्पो निःशेषाशेषचेष्टितः स्वावगम्यो लयः कोऽपि जायते वाग अगोचरः यत्र दृष्टिर्लयस्तत्र भूतेन्द्रियसनातनी सा शक्तिर्जीवभूतानां द्वे अलक्ष्ये लयं गते लयो लय इति प्राहुः कीदृशं लयलक्षणम् अपुनर्वासनोत्थानात् लयो विषयविस्मृतिः वेदशास्त्रपुराणानि सामान्यगणिका इव एकैव शाम्भवी मुद्रा गुप्ता कुलवधूरिव अथ शाम्भवी अन्तर्लक्ष्यं बहिर्दृष्टिर्निमेषोन्मेषवर्जिता एषा सा शाम्भवी मुद्रा वेदशास्त्रेषु गोपिता अन्तर्लक्ष्यविलीनचित्त पवनो योगी यदा वर्तते दृष्टया निश्चलयतारया बहिरधः पश्यन्नपि मुद्रेयं खलु शाम्भवी भवती सा लब्धा प्रसादाद्गुरोः शून्यशून्यविलक्षणं स्फुरति तत्तत्त्वं पदं शाम्भवम् श्रीशाम्भव्याश्च खेचर्या अवस्थाधामभेदतः भवेच्चित्तलयानन्दः शून्यचित्सुखरूपिणी तारे ज्योतिषि संयोज्य किञ्चिदुन्नमयेद्भुवौ पूर्वयोगं मनो युञ्जन् नुन्मनीकारकः क्षणात् केचिदागमजालेन केचिन्निगमसङ्कुलैः केचित्तकेण मुह्यन्ति नैव जानन्ति तारकम् अर्धोन्मीलितलोचनः स्थिर मनानासाग्रदत्ते क्षणश चन्द्रार्कावपि लीनतामुपनयन् निस्पन्दभावेन यः ज्योतिरूपमशेषबीजमखिलं दैदीप्यमानं परं तत्त्वं तत्पदमेति वस्तु परमं वाच्यं किमत्राधिकम् दिवा न पूजयेत् लिङ्गं रात्रौ चैव न पूजयेत् सर्वदा पूजयेत् लिङ्गं दिवा रात्रिनिरोधतः अथ खेचरी सव्यदक्षिणनाडिस्थो मध्ये चरति मारुतः तिष्ठत्ते खेचरी मुद्रा तस्मिन् स्थाने न संशयः इडापिङ्गलयोर्मध्ये शून्यं चैवानिलं ग्रसेत् तिष्ठते खेचरी मुद्रा तत्र सत्यं पुनः पुनः सूर्यचन्द्रमसोर्मध्ये निरालम्बान्तरे पुनः संस्थिता व्योमचक्रे या सा मुद्रा नाम खेचरी सोमाद्यत्रोदिता धारा साक्षात् सा शिववल्लभा पूरयेदतुलां दिव्यां सुषुम्णां पश्चिमे मुखे पुरस्ताच्चैव पूर्येत निश्चिता खेचरी भवेत् अभ्यस्ता खेचरी मुद्रान् उन्मनी सम्प्रजायते भ्रुवोर्मध्ये शिवस्थानं मनस्तत्र विलीयते ज्ञातव्यं तत्पदं तुर्यं तत्र कालो न विद्यते अभ्यसेत् खेचरीं तावद् यावद्योगनिद्रितः सम्प्राप्तयोगनिद्रस्य कालो नास्ति कदाचन निरालम्बं मनः कृत्वा न किञ्चिदपि चिन्तयेत् स बाह्याभ्यन्तरं व्योम्नि घटवतिष्ठति ध्रुवं बाह्यवायुर्यथा लीनः तथा मध्यो न संशयः स्वस्थाने स्थिरतामेति पवनो मनसा सह एवम् अभ्यस्ततस्तस्य वायुमार्गे दिवानिशम् अभ्यासाज्जीर्यते वायुः मनस्तत्रैव लीयते अमृत हि प्लावयेद्देह मापादतलमस्तकं सिद्धयत्येव महाकायो महाबलपराक्रमः शक्तिमध्ये मनः कृत्वा शक्तिं मानसमध्यगां मनसा मन आलोक्य धारयेत् परमं पदं
क्षय मध्ये कुरु चात्मानमात्ममध्ये च खं कुरु सर्वं च क्षयमयं कृत्वा न किञ्चिदपि चिन्तयेत् अन्तः शून्यो बहिः शून्यः शून्यः कुम्भ इवाम्बरे अन्तः पूर्णो बहिः पूर्णः पूर्णः कुम्भ इवार्णवे बाह्यचिन्ता न कर्तव्या तथैवान्तरचिन्तनं सर्वचिन्तां परित्यज्य नैकिञ्चिदपि चिन्तयेत् सङ्कल्पमात्रकलनैव जगत्समग्रं सङ्कल्पमात्रकलनैव मनोविलासः सङ्कल्पमात्रमतिमुत्सृज्य निर्विकल्पम् आश्रित्य निश्चयमवाप्नुहि रामशान्तिं कर्पूरमनले यद्वत् सैन्धवं सलिले यथा तथा सन्धीयमानं च मनस्तत्त्वे विलीयते ज्ञेयं सर्वं प्रतीतं च ज्ञानं च मन उच्यते ज्ञानं ज्ञेयं समं नष्टं नान्यः पन्था द्वितीयकः मनोदृश्यमिदं सर्वं यत्किञ्चित् सचराचरं मनसो ह्युन्मनीभावात् द्वैतं नैवोल्लभ्यते ध्येयवस्तुपरित्यागात् विलयं यान्ति मानसं मनसो विलये जाते कैवल्यमवशिष्यते एवं नानाविधोपायः सम्यक् स्वानुभवान्वितः समाधिमार्गः कथितः पूर्वाचार्यैर्महात्मभिः सुषुम्नायै कुण्डिलन्यै सुधायै चन्द्रजन्मने मनोन्मन्यै नमस्तुभ्यं महाशक्त्यै चिद आत्मने अशक्यतत्त्वबोधानां मूढानामपि सम्मतं प्रोक्तं गोरक्षनाथेन नादोपासनमुच्यते। ॐ चतुर्थोपदेशः नमः शिवाय गुरवे नादबिन्दुकलात्मने निरञ्जनपदं याति नित्यं तत्र परायणः अथेदानीं प्रवक्ष्यामि समाधिक्रममुत्तमं मृत्युघ्नं च सुखोपायं ब्रह्मानन्दकरं परं राजयोगः समाधिश्च उन्मनी च मनोन्मनी अमरत्वं लयस्तत्त्वं शून्यशून्यं परं पदम् अमनस्कं तथा द्वैतं निरालम्बं निरञ्जनं जीवनमुक्तिश्च सहजा तुर्यचेत्येकवाचकः सलिले सैन्धवं यद्वत् साम्यं भजति योगतः तथात्ममनसोरैक्यं समाधिरभिधीयते यदा संक्षीयते प्राणो मानसं च प्रलीयते तदा समरसत्वं च समाधिरभिधीयते तत्समं च द्वयोरैक्यं जीवात्म परमात्मनोः प्रनष्टसर्वसङ्कल्पः समाधिः सोऽभिधीयते राजयोगस्य माहात्म्यं को वा जानाति तत्त्वतः ज्ञानं मुक्तिः स्थितिः सिद्धिर्गुरुवाक्येन लभ्यते दुर्लभो विषयत्यागो दुर्लभं तत्त्वदर्शनं दुर्लभा सहजावस्था सद्गुरोः करुणां विना विविधैरासनैः कुम्भैर्विचित्रैः करणैरपि प्रबुद्धायां महाशक्तौ प्राणः शून्ये प्रलीयते उत्पन्नशक्तिबोधस्य त्यक्तनिःशेषकर्मणः योगिनः सहजावस्था स्वयमेव प्रजायते सुषुम्णावाहिनी प्राणे शून्ये विशति मानसे तदा सर्वाणि कर्माणि निर्मूलयति योगवित् अमराय नमस्तुभ्यं सोऽपि कालस्त्वयाजितः पतितं वदने यस्य जगदेतच्चराचरं चित्ते समत्वमापन्ने वायौ व्रजति मध्यमे तदा मरोलिवज्रोलि सहजोलि प्रजायते ज्ञानं कुतो मनसि सम्भवतीह तावत् प्राणोऽपि जीवति मनो म्रियते न यावत् प्राणो मनोद्वयमिदं विलयं नयेद्यो मोक्षं स गच्छति नरो न कथञ्चिदन्यः ज्ञात्वा सुषुम्ना सदभेदं कृत्वा वायुं च मध्यगं स्थित्वा सदैव सुस्थाने ब्रह्मरन्ध्रे निरोधयेत् सूर्यचन्द्रमसौधत्तः कालं रात्रिन्दिवात्मकं भोक्तृसुषुम्नकालस्य गुह्यमेतदुदाहृतं
शेषात्स्त्वेव निरर्थकः। वायुः परिचितो यस्मात् अग्निना सह कुण्डलीं बोधयित्वा सुषुम्नायां प्रविशेद निरोधतः। सुषुम्नवाहिनी प्राणे सिद्ध्यत्येव मनोन्मनि। अन्यथा त्वितराभ्यासः प्रयासायैव योगिनां पवनो बध्यते येन मनस्तेनैव बध्यते मनश्च बध्यते येन पवनस्तेन बध्यते। हेतुद्वयं तु चित्तस्य वासना च समीरणः तयोर्विनष्ट एकस्मिन् तौ द्वावपि विनश्यतः। मनो यत्र विलीयेत पवनस्तत्र लीयते पवनो लीयते यत्र मनस्तत्र विलीयते। दुग्धाम्भुवत्समीलितावुभौ तौ तुल्यक्रियौ मानसमारुतौ हि यत्तो मरुत्तत्र मनः प्रवृत्तिर्यतो मनस्तत्र मरुत्प्रवृत्तिः। तत्रैकनाशादपरस्य नाश एकप्रवृत्तेरपरप्रवृत्तिः। अधस्त्वयोश्चेन्द्रियवर्गवृत्तिः प्रध्वस्तयोर्मोक्षपदस्य सिद्धिः। रसस्य मनसश्चैव चञ्चलत्वं स्वभावः रसो बद्धो मनो बद्धं किं न सिद्ध्यति भूतले। चित्तं न सुप्तं नो जाग्रत् स्मृति विस्मृतिवर्जितं न चास्तमेति नोदेति यस्यासौ मुक्त एव सः। न विजानाति शीतोष्णं न दुःखं न सुखं तथा न मानं नोपमानं च योगियुक्तः समाधिना स्वस्थो जाग्रद्वस्थायां सुप्तवद्योऽवतिष्ठते। निःश्वासोच्छ्वासहीनश्च निश्चितं मुक्त एव सः। अवध्यः सर्वशस्त्राणाम् अशक्यः सर्वदेहिनाम् अग्राह्यो मन्त्रयन्त्राणां योगियुक्तः समाधिना। यावन्नैव प्रविशति चरन्मारुतो मध्यमार्गे यावद् विदुर्न भवति दृढः प्राणवातप्रबन्धात् यावद्ध्याने सहज सदृशं जायते नैव तत्त्वं तावज्ञानं वदति तदिदं दम्भमिथ्याप्रलापः। ॐ